श्रीश्रीनिवासगद्यं श्रीमदखिलमहीमण्डलमण्डनधरणीधरमण्डलाखण्डलस्य धर निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचल वृषभाचल नारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य श्रीशैलपूर्ण त्वनिधि तत्त्वनिधि भक्तिगुणपूर्णश्रीशैलपूर्णगुणवशंवद परमपुरुषकृपापूरविभ्रमदतुङ्गशृङ्गगलद्गगनगङ्गासमालिङ्गितस्य सीमातिगगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रय सुरधामालय

कलितोद्यमविलसद्यममुनिगणनिषेव्यमाणप्रत्यक्षीभवन्निज सलि मज्जन न मज्जननिखिलपापनाशन पापनाशनतीर्थाब्द्यासि तस्य मुरारिसेवकजरादिपीडितनिरार्तिजीवन निराशभूसुर वरातिसुन्दरसुराङ्गनारतिकराङ्गसौष्ठवकुमारताकृति कुमारतारकसमापनोदयदमानपातकमहापदामय विहापनोदितसकलभुवनविदितकुमारधाराभिधानतीर्थादिष्टि तस्या धरणीतलगतसकलहतकलिलशुभसलिलगतबहुल विविधमलहति चतुररुचिरतर विलोकनमात्र विदलितविविधमहापातकस्वामि पुष्करिणी समेतस्या बहुसङ्कटनरकावटपतदुत्कटकलिकङ्कटकलुषोद्भट जनपातकविनिपातकरुचिनाटक करहाटक कलशाहृत हतिनिरतज्जनसतनिरर्गलपेपीयमानः सलिलसंभृतविशङ्कटकटाहर्तीर्थविभूषितस्य एवमादिमभूरिमञ्जिम निवासस्य निवा श्रीमतो वेङ्कटाचलस्य शिखरशेखरमहाकल्पशाखी खर्वीभवदति गर्वीकृतगुरुमेर्वीशगिरिमुखोर्वीधरकुलदर्वीकरदयितोर्वीधरशिखरोर्वी सततसदुर्वी कृतिचरणवघनगर्वचर्वणनिपुणतनुकिरणमसृणितग्गिरिशिखरशेखरतरुनिकर तिमिरः वाणीपतिशर्वाणि दयितेन्द्राणीश्वर मुखनाणीयोरसर्वेणी निभशुभवाणीनुतमहिमाणि यस्तरकोणि वैमानिकगुरुभूमादिकगुणरामानुजकृत धामाकरकरधामारीधरलालामच्छकनकदामायित

रेखाद्वयरुचिरः सुविकस्वरधळभास्वरकमलोदरगतमेदुरनवकेसरततिभासुरपरिपिञ्जरकनकाम्बरकलितादरललितोदर तदालम्बजम्बरिपु मणिस्तम्बगम्भीरीमदभंस्तम्बन समुज्झुम्भमाणपीवरोरुयुगण तदालम्बपृथुलकदलीमुकुलमदहरणजङ्घालजङ्गायुगळः नव्यदलभव्यकलपीतमलशोणिमलसन्मुदुलसत्किसलयाश्रुजलकारी बलशोणतलपदकमलनिजाश्रयबलबन्दीकृतशरदिन्दुमण्डली विभ्रमदादब्र शुभ्र पुनर्भवाधिष्ठिताङ्गुली गाढ निपीडितपद्मासनः जानुतलावदिलम्बिविडम्बितवारण शुण्डादण्डविजृम्बितनीलमणिमयकल्पकशाखाविभ्रमदायि मृणाललतायतसमुज्ज्वलतरकनकवलयवेल्लीतैकतरबाहुदण्डयुगलः

नाभीमण्डलपर्यन्तलम्बमानप्रालम्ब दीप्तिसमालम्बितविशालवक्षस्तलः गङ्गाझरतुङ्गाकृतिभङ्गावळिभङ्गावः सौदावळि धारानि बहारावळि गोहान्तरमोहावह महिममश्रुणितमहातिमिरः पिङ्गाकृतिभृङ्गारुनिभाङ्गारदलाङ्गामलनिष्कासित दुष्कार्यघनिष्कावळि दीपप्रभनिपच्छवीतापप्रद कनकमालिकापिषङ्गित मदविहति चतुरतर पृथुलतरः सरसतर कनकसरमयरुचिरकण्ठिका कमनीयकण्ठः वाताशनाधिपतिशयनकमनपरिचरणरतिसमेताखिल पणधरततिमतिकरकनकमय कनकमय नागाभरणपरिवीताखिलाङ्गावगमित शयनभूताहि राजजातातिशयः रविकोटि रवराटीकितवाटी रसधाटीधरमणिगणकिरणविसरण सततविदुततिमिरमोहगर्भगेहः अपरिमितविधुवनभरिताखण्डब्रह्माण्डमण्डलपि चण्डिलः आर्याधूर्यानन्तर्या पवित्रखनित्रपातपाती कृतनिजचुबुकगतव्रणकिणविभूषणवहनसूचितश्रितजनवत्सलतातिशयः मड्डुड्डिण्डिमढमरुझर्झरकाहळी पटहावळी मृदुमर्दलाली मृदङ्गधुन्दुबिढक्किकामुखं हृद्यवाद्यकमधुरमङ्गलनादमेदुरविश्रुमरसरसगान रसरुचिरसन्ततसन्तन्यमाननित्योत्सवपक्षोत्सवमासोत्सव संवत्सरोत्सवादिविधोत्सव कृतानन्दः श्रीमदानन्दनिलयविमानवासः सततपद्मालया पदपद्मरेणु पदपद्मरेणुसञ्चितवक्षस्थलपटवासः श्रीश्रीनिवासः सुप्रसन्नो विजयताम् श्री अलमेल्मङ्गासमेतश्रीश्रीनिवासस्वामी सुप्रीतः सुप्रसन्नो वरदो भूत्वा पालाश, बिल्व, पुन्नाग चूत कदली चन्दन चम्पक मञ्जुळ मन्दार हिन्तालादितिलक मातुलुङ्ग नारिकेळ क्रौञ्चाशोक माधुकामलक हिन्दुक नागकेतक पूर्णकुन्द पूर्णगन्धरसकन्दवन मञ्जुळर्जूर सालकोविदार हिन्ताल पनस विकटवैकस वरुण तरुण विचुलङ्का शाश्वयक्षवसुधवर्मादमन्त्रिणी तिन्त्रिणी बोधन्यग्रोदघटपटलजम्बूमतल्ली वीरथचुल्ली वसति वासति जीवनि पोषणी प्रमुखनिकलसन्दोहतमालमालामहित विराजमानचषकमयूरहंस

पुरवकझल्लरी नृत्यगीता नृत्यगीतालवाद्य कुम्भवाद्य पञ्चमुखवाद्य अहमीमार्गन्नटीवाद्य किटिकुन्तलवाद्य सुरटीचौण्डोवाद्य तिमिलकवितालवाद्य धराग्रवाद्यघण्टाताडनब्रह्मतालसमतालकोट्टरीताळ ढक्करीताळयक्काळदारावाद्य पटः काञ्चवाद्य भरतनाट्यालङ्कार किन्नर किं पुरुषरुद्रवीणा वायुवीणा तुम्बुरवीणा गान्धर्व नारदवीणा सर्वमण्डलरावण हस्तवीणास्तलङ्क्रियालङ्क्रियालङ्कृतानेकविध वाद्य वापीकूपतटाकादि गङ्गा यमुना रेवा वरुणा शोणनदी शोभनदी सुवर्णमुखी वेगवती वेत्रवती क्षीरनदी बाहुनदी गरुडनदी कावेरी ताम्रपर्णि प्रमुखाः महापुण्यनद्यः सकलतीर्थैः सहोभयकूलङ्गतसदा प्रवाहरुग्यजुस्सामथर्वण वेदशास्त्रेतिहासपुराणसकलविद्याघोष भानुकोटिप्रकाशचन्द्रकोटिसमान नित्यकल्याण परम्परोत्तराभिवृद्धिर्भूयादि भवन्तो महन्तोऽनुगृहन्तु ब्रह्मण्यो राजा धार्मिकोऽस्तु देशोऽयम् निरुपद्रवोऽस्तु सर्वे साधुजनाः सुखिनो विलसन्तु समस्तसन्मङ्गलानि सन्तु उत्तरोत्तराभिवृद्धिरस्तु सकलकल्याणसमृद्धिरस्तु